इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां समायोजिते उपवेशने महदयं निर्णयो नीतः यत् सीबीएसई बोर्ड इत्याख्यस्य केन्द्रीय माध्यमिक परीक्षा संघस्य परीक्षाः निरस्तीकृताः। प्रधानमन्त्रिणा उक्तं यत् बालानां सुरक्षा स्वास्थ्यं च सर्वोपरि अस्ति। देशः कोविड संक्रमणेन स्वस्थता दिशि दृढतया अग्रेसरति। एतदन्तराले स्वस्थतामानं संवर्ध्य 90.92% अंकितम्। डीआरडीओ द्वारा कोरोना संक्रमणस्य उपचाराय प्रयोज्यमानस्य 2DG इति चूर्णौषधस्य प्रयोगाय दिङ्निर्देशाः प्रख्यापिताः। अपि च प्रशासनेन ह्यः निखिलेऽपि देशे एकं राष्ट्रं एकं मानकम् इति योजना समारब्धा। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तः अपि यथायोग्यं सूच्यौषधं स्वीकृत्य अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनाशिकावरकं धारयन्तु। सामाजिकदूरतां परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। सीबीएसई बोर्ड इत्याख्यस्य केन्द्रीय माध्यमिक परीक्षा संघस्य परीक्षा विषयिक संशयेषु विरामो जातः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां भौमवासरिके समायोजिते उपवेशने महदयं निर्णयो नीतः यत् एताः परीक्षाः निरस्तीकृताः इति। प्रधानमन्त्रिणा ह्यः राज्यैः अन्यैश्च हितधारकैः सह विमर्शानन्तरं परीक्षाः निरस्तीकरणस्य निर्णयो नीतः। उपवेशनेऽस्मिन् प्रधानमन्त्रिणा उक्तं यत् बालानां सुरक्षा स्वास्थ्यं च सर्वोपरि अस्ति। एतादृशे काले छात्रान् मानसिक संतापे पातनं न सुकरम्। उपवेशनेऽस्मिन् प्रधानमन्त्रिणा परीक्षा संघस्य अधिकारिणः निर्दिष्टाः यत् ते छात्राणां परीक्षा परिणामाः परिशोधित मानदण्डानुसारि सुसमये च निर्मापयन्तु इति। तेन अस्य निर्णयस्य आधारः छात्रहितैषिता एव अस्ति इत्यपि उक्तम्। तेन अग्रे प्रतिपादितं यत् परीक्षायाः विषयः छात्रेषु अभिभावकेषु अध्यापकेषु च चिन्तां जनयन् आसीत्। तस्य शमनमपि अत्यावश्यकम्। शिक्षक अभिभावकादिभिः छात्रेषु संवेदनशीलतायाः व्यवहारः करणीयः इत्यपि श्रीमता मोदिना उक्तम्। प्रधानमन्त्रिणा अग्रेपि उक्तं यत् राष्ट्रे महामार्याः स्थितिः सम्प्रत्यपि वर्तमाना अस्ति। भवतु नाम संख्याः अपचीयमानाः स्युः। देशः कोविड संक्रमणेन स्वस्थता दिशि दृढतया अग्रेसरति। एतदन्तराले स्वस्थतामानं संवर्ध्य 90.92% अंकितम्। कोविड संक्रमणापेक्षया स्वस्थीभूतानां जनानां संख्या विगत 20 दिनेभ्यः उत्तरोत्तरं वर्धते। एतदन्तराले ह्यस्तनं यावत् स्वस्थतामितिः संवर्ध्य 0.92% अंकिता। साम्प्रतं यावत् 60,21,20,000+ जनेभ्यः सूच्यौषध वितरणमस्ति विहितम्। एतेषु 18 वर्षतोऽधिकवयोमितेभ्यः जनेभ्यः 2 कोटितोऽधिकानि कोविड सूच्यौषधानि वितरणेन नूतनं कीर्तिमानं स्थापितमस्ति। सूच्यौषध वितरणाभियानस्य तृतीयः चरणः मईमासस्य प्रथमदिनांकात् समारब्धो वर्तते, यस्मिन् हि द्रुतगत्या टीकाकरणं प्रचलति। डीआरडीओ इत्याख्येन रक्षानुसंधान एवं विकास संघटनेन कोरोना संक्रमणस्य उपचारार्थं लाभप्रदस्य 2DG इति नाम्नः चूर्णौषधेः प्रयोगाय दिशानिर्देशाः प्रदत्ताः। अवसरेऽस्मिन् भारतीय औषधि महानियन्त्रकद्वारा स्वीकृतमिदं यत् औषधं चिकित्सकीय परामर्शानन्तरमेव प्रदातव्यम्। एतद्धि कोरोना संक्रमितानां उपचारे सहायक औषधिरूपेण आपत्कालिक उपयोगाय सद्यः प्रशासनेन अपि स्वीकृतमस्ति। ह्यः वैश्विक अभिभावक दिवसः आसीत्। सहैव ह्यः एव विश्व संस्कृत पत्रकारिता दिवसोऽपि आसीत्। तस्यापि सर्वेभ्यः संस्कृत रसिकेभ्यः वर्धापनानि। रक्षामन्त्री राजनाथ सिंहः ह्यः ऑस्ट्रेलियायाः रक्षामन्त्रिणा पीटर डूटुंग इत्यनेन सह दूरभाषद्वारा वार्तालापम् अकरोत्। उभौ नेतारौ कोविड महामारीं विरुध्य उभाभ्यां देशाभ्याम् उत्थापित पदक्रमाणां विषये चर्चां कृतवन्तौ। प्रशासनेन ह्यस्तनात् निखिलेऽपि देशे एकं राष्ट्रं एकं मानकम् इति योजना समारब्धा। एतस्य उद्देश्यं विभिन्न मानक विकास संघटनैः स्वीकृत मानकानां समन्वयीकरणम् अस्ति इति वार्ताः।